परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इमं विवस्वते योगम्। इमं विवस्वते योगम्। प्रोक्तवानहमव्ययम्। प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह। विवस्वान्मनवे प्राह। मनुरिक्ष्वाकवे ब्रवीत्। मनुरिक्ष्वाकवे ब्रवीत्।